इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। नेपालदेशे आकस्मिक आप्लावेन 84,300 पर्यटकाः विलीनाः, यत्र शताधिक भारतीयाः संदिग्धाः। प्रधानमन्त्रिणा नरेन्द्र मोदिना नेपाल प्रधानमन्त्रिणा बालेन्द्र शाहेन सह वार्ता विहिता, शोकसंवेदना व्यक्ता, मानवीय सहायतायै च आश्वासनं दत्तम्। नेपालस्य आप्लावेन गण्डक नद्याः जलस्तरवृद्धेः आशंकां विलोक्य बिहारराज्येन जलप्लावन सज्जता तीव्रीकृता। गृहमन्त्रिणा अमितशाहेन सर्वविधसहायतां प्रदातुं दृढाश्वासनं दत्तम्। देशे प्रसृत्यमानान् इन्फ्लुएन्जा प्रकरणान् विलोक्य IMA संस्थया स्वास्थ्यसञ्चेतना प्रख्यापिता। न भेतव्यं न च संक्षोभः करणीयः, सर्वैः केवलं जागरूकता परिपालनीया इति संस्थया उद्घोषितम्। टोरंटो नगरे वित्तमन्त्रिणः उद्घोषः, तीव्रनगरीकरणेन प्राविधिकक्रान्त्या च भारतस्य संरचनात्मकं रूपान्तरणं जायमानमस्ति। अपि च कोलम्बो स्पर्धायां श्रीलङ्कादलस्य दृढः प्रत्याघातः। फॉलो ऑन प्राप्य अपि चतुर्थदिवसान्ते भारतस्य उपरि 16 धावनाङ्कानाम् अग्रता। अथ वार्ताः विशदीकृत्य। नेपालदेशस्य रसुवाक्षेत्रे अद्य प्रातः भोटे-कोशी नद्याम् आगतेन आकस्मिकजलाप्लावेन महती विभीषिका सञ्जाता, यत्र शताधिकान् भारतीयपर्यटकान् समेत्य 84,300 पर्यटकाः विलुप्ताः। नेपालपर्यटनपरिषदः अनुसारं विलुप्तेषु 84,300 पर्यटकेषु 91,200 वैदेशिकनागरिकाः अथ च 93 नेपाली नागरिकाः सन्ति। वैदेशिकेषु भारतस्य 5,100 पर्यटकान् अतिरिच्य ब्रिटेन, ऑस्ट्रेलिया, अमेरिका, मलेशिया, दक्षिण अफ्रीका, नीदरलैंड देशानां नागरिकाः सम्मिलिताः। पर्यटनमण्डलेन स्पष्टीकृतं यत् एते अङ्काः प्राथमिकाः सन्ति, सहैव यात्राभिकरणैः स्थानिकप्रशासनसंस्थाभिः सह तेषां प्रमाणीकरणं क्रियमाणमस्ति। जलाप्लावेन रसुवाक्षेत्रे व्यापकः विनाशो जातः, येन पर्यटकानां सुरक्षां विषयीकृत्य गभीरचिन्ता समुत्पन्ना। प्रधानमन्त्री नरेन्द्र मोदी अद्य स्वकीय नेपालसमकक्षेण प्रधानमन्त्रिणा बालेन्द्र शाहेन सह दूरभाषमाध्यमेन वार्ताम् अकरोत्। अथ च नेपालदेशे जलाप्लावेन सञ्जातायां जनधनहानौ गभीरं दुःखं च प्राकटयत्। प्रधानमन्त्री मोदी सामाजिकसञ्चारपटले अलिखत् यत् अस्मिन् सङ्कटकाले भारतस्य जनाः नेपालदेशेन सह स्थिताः। सः असूचयत् यत् भारतं नेपालदेशाय सर्वसम्भवं मानवीयसाहाय्यं प्रदातुं पूर्णतया सज्जं वर्तते। प्रधानमन्त्रिणा प्रतिपादितं यत् उभयोः देशयोः समुद्धरणदलानि मिलित्वा रक्षणकार्याणि कुर्वन्ति। नेपालदेशे सञ्जातेन आकस्मिकजलाप्लावेन अथ च गण्डकनद्याः जलस्तरे आकस्मिकवृद्धेः सम्भावनया बिहारसर्वकारेण जलौघपूर्वसज्जता तीव्रीकृता। राज्यस्य 6 जनपदाः पश्चिमचम्पारण, पूर्वचम्पारण, गोपालगंज, सारण, मुजफ्फरपुर, वैशाली चेत्यादयः उच्चसतर्कतायां स्थापिताः सन्ति। अपरत्र सीतामढ़ी, शिवहर सहितानाम् अन्येषां जनपदानां मण्डलाधिकारिणः अपि स्थितेः उपरि निरन्तरं सूक्ष्मेक्षिकया दृष्टिं स्थातुं निर्दिष्टाः। पश्चिमचम्पारण मण्डलस्थे बगहा क्षेत्रे अथ च वैशाली मण्डले निम्नभूमिक्षेत्रेषु निवसन्तः जनाः शीघ्रतया सुरक्षितस्थानानि प्रति प्रस्थातुं निवेदिताः। गण्डकनद्यां जलप्रवाहवृद्धेः सम्भावनां विलोक्य NDRF दलं गोपालगंजे, बेतियानगरे च नियोजितम्। मुख्यमन्त्री सम्राट चौधरी अवदत् यत् स्थितेः सूक्ष्मनिरीक्षणार्थम् एका उच्चस्तरीयसमितिः गठिता वर्तते। भारतीयचिकित्सकसङ्घेन H1N1 इति इन्फ्लुएन्जा विषाणोः प्रसारे सावधानेन भवितुं जनसाधारणम् अभ्यर्थितम्। संघेन उक्तं यत् संक्रमणानां प्रभावः सौम्यः तथा स्वयमेव शम्यमानः अस्ति, अतः भये क्षोभे वा न कोऽपि हेतुः वर्तते।
संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि समुपलब्धो भविष्यति। केन्द्रीय वित्तमन्त्री निर्मला सीतारामन् अद्य प्रावोचत् यत् भारतं विश्वस्मिन् तीव्रतमगत्या प्रवर्धमाना प्रमुखार्थव्यवस्था वर्तते। सहैव अत्र निरन्तरविकासः, वर्धमानः उपभोगः, सुदृढं पुञ्जीविपणितन्त्रं चेत्येतेषाम् अद्वितीयं संयोजनं दृश्यते। अद्य कनाडादेशस्य टोरंटो नगरे भारतीयव्यापारसमुदायस्य प्रमुखसदस्यान् सम्बोधयन्ती श्रीमती सीतारामन् अवदत् यत् भारतस्य एतत् रूपान्तरणं संरचनात्मकमस्ति, यत्तु तीव्रनगरीकरणेन, वर्धमानेन मध्यमवर्गेण, विश्वस्तरीय डिजिटल मूलभूतसंरचनया च प्रेरितमस्ति। सा न्यवेदयत् यत् एते विकासाः अर्थव्यवस्थायाः प्रायः सर्वेषु क्षेत्रेषु नूतनावसरान् सृजन्ति। वित्तमन्त्रिणा वित्तीय वाणिज्यिक सेवायां क्रान्तिकारी परिवर्तनमानेतुं भारतस्य डिजिटल पारिस्थितिकी तन्त्रस्य भूमिका अपि प्रतिपादिता। सा केवलं परिशोधनक्षेत्रे एव न, अपितु आगामिवंशस्य डिजिटल वित्तीय संरचनायाः निर्माणे कनाडादेशस्य अधिकोषैः, फिनटेक् समवायैः, नियामकाङ्गैः च सह सहकार्यस्य महत्वपूर्णावसरान् प्रतिपादितवती। केन्द्रीयमन्त्री निर्मला सीतारामन् द्विपक्षीय व्यापारस्य, निवेशसम्बन्धानां, वित्तीय सहयोगस्य च सुदृढीकरणार्थं चतुर्दिवसीय सर्वकारीय यात्रायै ह्यः टोरंटो नगरं सम्प्राप्ता। राष्ट्रिय परीक्षण अभिकरणेन ज्ञापितं यत् अस्मिन्नेव सप्ताहे यूजीसी नेट, सीएसआईआर नेट तथा आईसीएआर परीक्षाणाम् अन्तिम उत्तरसूच्यः परीक्षापरिणामाश्च प्रकटीकरिष्यन्ते। एषा सामग्री एनटीए संस्थायाः आधिकारिक अन्तर्जालपटले स्थापयिष्यते। परीक्षार्थिभ्यः केवलं संस्थया प्रामाणिकसूचनासु एव विश्वासं विधातुम् उपदेशः दत्तः। दिल्ल्याः मुख्यमन्त्रिणी रेखा गुप्ता अद्य अवदत् यत् देशस्य प्रगतये महिलानां सशक्तीकरणम् अतीव आवश्यकं वर्तते। नवदिल्ल्यां दिल्ली लक्ष्मी योजनायाः स्वीकृतिपत्राणि वितरन्ती श्रीमती गुप्ता संसूचितवती यत् योजनायाः प्रारम्भात् सम्प्रति 22,000-9,00,000 अस्मिन् पञ्जीकरणं विहितम्। तया उक्तं यत् अद्य सार्ध-2,000 लाभार्थिभ्यः स्वीकृतिप्रमाणपत्राणि च हस्तान्तरितानि। मुख्यमन्त्रिणा प्रतिपादितं यत् औपचारिकताः पूरयित्वा एताः लाभार्थिमहिलाः अग्रिममासस्य प्रथमे दिनाङ्के सार्ध-2,000 वित्तीयसाहाय्यं प्राप्स्यन्ति। एषा सहायता महिलानां, बालकानां शिक्षणे, गृहपालने, लघुव्यापारे च स्वावलम्बनं प्रदास्यति। अत्रावधेयं यत् अस्याः योजनायाः मुख्यमुद्देश्यं महिलानां सशक्तीकरणं, स्वावलम्बनं च अस्ति। भारतीय जनता पार्टीति दलेन आरोपितं यत् कांग्रेसदलाय तस्य वरिष्ठनेतुः राहुलगान्धिनः कृते च महिला सशक्तीकरणं केवलं निर्वाचनघोषः एव वर्तते। अद्य नवदिल्ल्याम् एकं वार्ताहरसम्मेलनं सम्बोधयन्ती बांसुरी स्वराजः अवदत् यत् केन्द्रसर्वकारेण महिलानां सशक्तीकरणस्य उद्देश्येन लोकसभायां नारीशक्तिवन्दनाधिनियमः समुपस्थापितः। सा आरोपितवती यत् कांग्रेसदलेन अस्य विधेयकस्य विरोधः कृतः, सदने च अस्य अनुमोदनमार्गे विघ्नः उत्पादितः। हजरत पैगम्बर मुहम्मद वर्यस्य पावनजन्मजयन्ती ईद ए मिलादुन्नबी अद्य समग्रे राष्ट्रे महता धार्मिक उल्लासेन समारभ्यते। अस्मिन् पर्वणि तस्य दिव्यसन्देशान् विचारयितुं विविधगोष्ठ्यः, शोभायात्राश्च अनुष्ठीयन्ते। कोलम्बोनगरे द्वितीयान्तिमनिकषद्वन्द्वे भारतं विरुध्य फॉलो ऑन इत्यस्यानन्तरं चतुर्थदिनस्य क्रीडाविरामपर्यन्तं श्रीलङ्कादलेन द्वितीयपर्याये 6 क्रीडकानां हानौ 29,200 धावनाङ्काः सम्पादिताः इति वार्ताः।